श्रीवेङ्कटेश्वर वज्रकवचस्तोत्रम्। मार्कण्डेय उवाच नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलय प्राणं रक्षतु मे हरिः। आकाशराट् सुतानाथ आत्मानं मे सदावतु देवदेवोत्तमः पायात् देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन्मामकं कर्म साफल्यं नः प्रयच्छतु। य एतद्वज्रकवचम् अभेद्यं वेङ्कटेश्वरः सायं प्रातः पठेन्नित्यं मृत्युं तरति निर्भयः। नारायणो जगन्नाथो पारिजासनवन्दितः स्वामी पुष्करिणीवासी शङ्खचक्रगदाधरः पीताम्बरधरो देवो गरुडासनशोभितः कन्दर्पकोटिलावण्यः कमलायतलोचनः। इंदिरापति गोविन्दः चन्द्रसूर्यप्रभाकरः विश्वात्मा विश्वलोकेशो जय श्रीवेङ्कटेश्वरः। एतद्द्वादश नामानि त्रिसन्ध्यं यः पठेन्नरः दारिद्र्यदुःखनिर्मुक्तो धनधान्यसमृद्धिमान्। जनवश्यं राजवश्यं सर्वकामार्थसिद्धिदं दिव्यतेजः समाप्नोति दीर्घमायुश्च विन्दति ग्रहरोगादिनाशं च कामितार्थफलप्रदम् इह जन्मनि सौख्यं च विष्णुसायुज्यमाप्नुयात्। श्रीवेङ्कटेश्वर वज्रकवचस्तोत्रम्। मार्कण्डेय उवाच नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलय प्राणं रक्षतु मे हरिः। आकाशराट् सुतानाथ आत्मानं मे सदावतु देवदेवोत्तमः पायात् देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन्मामकं कर्म साफल्यं नः प्रयच्छतु। य एतद्वज्रकवचम् अभेद्यं वेङ्कटेश्वरः सायं प्रातः पठेन्नित्यं मृत्युं तरति निर्भयः। नारायणो जगन्नाथो पारिजासनवन्दितः स्वामी पुष्करिणीवासी शङ्खचक्रगदाधरः पीताम्बरधरो देवो गरुडासनशोभितः कन्दर्पकोटिलावण्यः कमलायतलोचनः।
इंदिरापतिगोविन्दः चन्द्रसूर्यप्रभाकरः विश्वात्मा विश्वलोकेशो जय श्रीवेङ्कटेश्वरः। एतद् 12 नामानि त्रिसन्ध्यं यः पठेन्नरः दारिद्र्यदुःखनिर्मुक्तो धनधान्यसमृद्धिमान्। जनवश्यं राजवश्यं सर्वकामार्थसिद्धिदं दिव्यतेजः समाप्नोति दीर्घमायुश्च विन्दति ग्रहरोगादिनाशं च कामितार्थफलप्रदम् इह जन्मनि सौख्यं च विष्णुसायुज्यमाप्नुयात्। श्रीवेङ्कटेश्वर वज्रकवचस्तोत्रम्। मार्कण्डेय उवाच नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम। सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलय प्राणं रक्षतु मे हरिः। आकाशराट्सुतानाथ आत्मानं मे सदावतु देवदेवोत्तमः पायात् देहं मे वेङ्कटेश्वरः। सर्वत्र सर्वकालेषु मङ्गाम्बाजानिरीश्वरः पालयेन्मामकं कर्म साफल्यं नः प्रयच्छतु। य एतद्वज्रकवचम् अभेद्यं वेङ्कटेश्वरः सायं प्रातः पठेन्नित्यं मृत्युं तरति निर्भयः। नारायणो जगन्नाथो पारिजासनवन्दितः स्वामी पुष्करिणीवासी शङ्खचक्रगदाधरः पीताम्बरधरो देवो गरुडासनशोभितः कन्दर्पकोटिलावण्यः कमलायतलोचनः। इंदिरापतिगोविन्दः चन्द्रसूर्यप्रभाकरः विश्वात्मा विश्वलोकेशो जय श्रीवेङ्कटेश्वरः। एतद् 12 नामानि त्रिसन्ध्यं यः पठेन्नरः दारिद्र्यदुःखनिर्मुक्तो धनधान्यसमृद्धिमान्। जनवश्यं राजवश्यं सर्वकामार्थसिद्धिदं दिव्यतेजः समाप्नोति दीर्घमायुश्च विन्दति ग्रहरोगादिनाशं च कामितार्थफलप्रदम् इह जन्मनि सौख्यं च विष्णुसायुज्यमाप्नुयात्।